व्याप्तचराचरभावविशेषं चिन्मयमेकमनन्तमनादिम् भैरवनाथमनाथशरण्यं वन्मयचित्ततया हृदि वन्दे। वन्मयमेतदशेषमिदानीं भाति मम त्वदनुग्रहशक्त्या। त्वं च महेश सदैव ममात्मा स्वात्ममयं मम तेन समस्तम्। स्वात्मनि विश्वगते त्वयि नाथे तेन न संसृतिभीतिकथास्ति। सत्स्वपि दुर्धर दुःखविमोहत्रासविधायिषु कर्मगणेषु अन्तकमां प्रतिमादृशमेनां क्रोधकरालतमां विनिधेहि। शङ्कर सेवन चिन्तन धीरो भीषण भैरव शक्तिमयोऽस्मि। अत्थमुपोढभवन्मय संविद्दीधितिदारितभूरितमिस्र मृत्युयमान्तक कर्म पिशाचैर्नाथ नमोऽस्तु न जातु बिभेमि। प्रोदित सत्य विबोधमरीचि प्रेक्षित विश्वपदार्थ सतत्वः भावपरामृत निर्भर पूर्णे पर्यहमात्मनि निर्वृतिमेमि। मानसगोचरमेति यदैव क्लेशदशातनुतापविधात्री क्लेशदशातनुतापविधात्री क्लेशदशातनुतामविधाय नाथ तदैव मम त्वदभेदस्तोत्रपरामृतवृष्टिरुदेति। शङ्कर सत्यमिदं व्रतदानस्नानतपो भवतापविदारि तावकशस्त्रपरामृतचिन्ता स्यन्दति चेत्तसि निर्वृतिधारा। नृत्यति गायति ऋष्यति गाढं संविधियं मम भैरवनाथ त्वां प्रियमाप्य सुदर्शनमेकं दुर्लभमन्यजनैः समयज्ञं। वसुरसपौषे कृष्णदशम्यामभिनवगुप्तस्तवमिममकरु येन विभुर्भवमरुसन्तापं शमयति जनस्य झटिति दयालु। तन्मयमेतदशेषमिदानीं भाति मम त्वदनुग्रहशक्त्या। त्वं च महेश सदैव ममात्मा स्वात्ममयं मम तेन समस्तम्। स्वात्मनि विश्वगते त्वयि नाथे तेन न संसृतिभीतिकथास्ति। सत्स्वपि दुर्धर दुःखविमोहत्रासविधायिषु कर्मगणेषु अन्तकमां प्रतिमादृशमेनां क्रोधकरालतमां विनिधेहि। शङ्कर सेवन चिन्तन धीरो भीषण भैरव शक्तिमयोऽस्मि। अत्थमुपोढभवन्मय संविद्दीधितिदारितभूरितमिस्र मृत्युयमान्तक कर्म पिशाचैर्नाथ नमोऽस्तु न जातु बिभेमि। प्रोदित सत्य विबोधमरीचि प्रेक्षित विश्वपदार्थ सतत्वः भावपरामृत निर्भर पूर्णे पर्यहमात्मनि निर्वृतिमेमि। मानसगोचरमेति यदैव क्लेशदशातनुतापविधात्री क्लेशदशातनुतापविधात्री क्लेशदशातनुतामविधाय नाथ तदैव मम त्वदभेदस्तोत्रपरामृतवृष्टि। व्रतदानस्नानतपोभवतापविदारि तावकशस्त्रपरामृतचिन्ता स्यन्दति चेत्तसि निर्वृतिधारा। नृत्यति गायति हृष्यति गाढं संविधियं मम भैरवनाथ त्वां प्रियमाप्य सुदर्शनमेकं दुर्लभमन्यजनैः समयज्ञं। वसुरसपौषे कृष्णदशम्यामभिनवगुप्तस्तवमिममकरो येन विभुर्भवमरुसन्तापं शमयति जनस्य झटिति दयालु। तन्मयमेतदशेषमिदानीं भाति मम त्वदनुग्रहशक्त्या त्वं च महेश सदैव ममात्मा स्वात्ममयं मम तेन समस्तम्। स्वात्मनि विश्वगते त्वयि नाथे तेन न संसृतिभीतिकथास्ति सत्स्वपि दुर्धर दुःखविमोहत्रासविधायिषु कर्मगणेषु। अन्तकमां प्रतिमादृशमेनां क्रोधकरालतमां विनिधेहि शङ्करसेवनचिन्तनधीरो भीषणभैरवशक्तिमयोऽस्मि। अत्थमुपोढभवन्मयसंविद्दीधितिदारितभूरितमिस्र मृत्युयमान्तककर्म पिशाचैर्नाथ नमोऽस्तु न जातु बिभेमि। प्रोदितसत्यविबोधमरीचि प्रेक्षितविश्वपदार्थसतत्वः भावपरामृतनिर्भरपूर्णे पर्यहमात्मनि निर्वृतिमेमि। मानसगोचरमेति यदैव क्लेशदशातनुतापविधात्री क्लेशदशातनुतापविधात्री क्लेशदशातनुतामविधाय नाथ तदैव मम त्वदभेदस्तोत्रपरामृतवृष्टिरुदेति। शङ्करसत्यमिदं व्रतदानस्नानतपोभवतापविदारि तावकशस्त्रपरामृतचिन्ता स्यन्दति चेत्तसि निर्वृतिधारा। नृत्यति गायति हृष्यति गाढं संविधियं मम भैरवनाथ त्वां प्रियमाप्य सुदर्शनमेकं दुर्लभमन्यजनैः समयज्ञं। वसुरसपौषे कृष्णदशम्यामभिनवगुप्तस्तवमिममकरो येन विभुर्भवमरुसन्तापं शमयति जनस्य झटिति दयालु। तन्मयमेतदशेषमिदानीं भाति मम त्वदनुग्रहशक्त्या त्वं च महेश सदैव ममात्मा स्वात्ममयं मम तेन समस्तम्। स्वात्मनि विश्वगते त्वयि नाथे तेन न संसृतिभीतिकथास्ति सत्स्वपि दुर्धर दुःखविमोहत्रासविधायिषु कर्मगणेषु। अन्तकमां प्रतिमादृशमेनां क्रोधकरालतमां विनिधेहि शङ्करसेवनचिन्तनधीरो भीषणभैरवशक्तिमयोऽस्मि। अत्थमुपोढभवन्मयसंविद्दीधितिदारितभूरितमिस्र मृत्युयमान्तककर्म पिशाचैर्नाथ नमोऽस्तु न जातु बिभेमि। प्रोदितसत्यविबोधमरीचि प्रेक्षितविश्वपदार्थसतत्वः भावपरामृतनिर्भरपूर्णे पर्यहमात्मनि निर्वृतिमेमि। मानसगोचरमेति। मानसगोचरमेति यदैव क्लेशदशातनुतापविधात्री। क्लेशदशातनुतापविधात्री। क्लेशदशातनुतामविधाय नाथ तदैव मम त्वद्भेदस्तोत्रपरामृतवृष्टिरुदेति। शङ्कर सत्यमिदं व्रतदानस्नानतपो भवतापविदारि तावकशस्त्रपरामृतचिन्ता स्यन्दति चेत्तसि निर्वृतिधारा। नृत्यति गायति ऋष्यति गाढं संविधियं मम भैरवनाथ त्वां प्रियमाप्य सुदर्शनमेकं दुर्लभमन्यजनैः समयज्ञं। वसुरसपौषे कृष्णदशम्यामभिनवगुप्तस्तवमिममकरु येन विभुर्भवमरुसन्तापं शमयति जनस्य झटिति दयालु। तन्मयमेतदशेषमिदानीं भाति मम त्वदनुग्रहशक्त्या त्वं च महेश सदैव ममात्मा स्वात्ममयं मम तेन समस्तम्। स्वात्मनि विश्वगते त्वयि नाथे तेन न संसृतिभीतिकथास्ति सत्स्वपि दुर्धर दुःखविमोहत्रासविधायिषु कर्मगणेषु। अन्तकमां प्रतिमादृशमेनां क्रोधकरालतमां विनिधेहि। शङ्कर सेवन चिन्तन धीरो भीषण भैरव शक्तिमयोऽस्मि। अत्थमुपोढभवन्मय संविद्दीधिति दारितभूरितमिश्र मृत्युयमान्तक कर्म पिशाचैर्नाथ नमोऽस्तु न जातु बिभेमि। प्रोदित सत्य विबोध मरीचि प्रेक्षित विश्वपदार्थ सतत्वः भावपरामृत निर्भर पूर्णे पर्यहमात्मनि निर्वृतिमेमि। मानसगोचरमेति यदैव क्लेशदशातनुतापविधात्री। क्लेशदशातनुतापविधात्री। क्लेशदशातनुतामविधाय नाथ तदैव मम त्वद्भेदस्तोत्रपरामृतवृष्टिरुदेति। शङ्कर सत्यमिदं व्रतदानस्नानतपो भवतापविदारि तावकशस्त्रपरामृतचिन्ता स्यन्दति चेत्तसि निर्वृतिधारा। नृत्यति गायति ऋष्यति गाढं संविधियं मम भैरवनाथ त्वां प्रियमाप्य सुदर्शनमेकं दुर्लभमन्यजनैः समयज्ञं। वसुरसपौषे कृष्णदशम्यामभिनवगुप्तस्तवमिममकरु येन विभुर्भवमरुसन्तापं शमयति जनस्य झटिति दयालु। तन्मयमेतदशेषमिदानीं भाति मम त्वदनुग्रहशक्त्या त्वं च महेश सदैव ममात्मा स्वात्ममयं मम तेन समस्तम्। स्वात्मनि विश्वगते त्वयि नाथे तेन न संसृतिभीतिकथास्ति सत्स्वपि दुर्धर दुःखविमोहत्रासविधायिषु कर्मगणेषु। अन्तकमां प्रतिमादृशमेनां क्रोधकरालतमां विनिधेहि। शङ्कर सेवन चिन्तन धीरो भीषण भैरव शक्तिमयोऽस्मि। अत्थमुपोढभवन्मय संविद् दीधितिदारितभूरितमिश्र मृत्युयमान्तक कर्म पिशाचैर्नाथ नमोऽस्तु न जातु बिभेमि। प्रोदित सत्य विबोध मरीचि प्रेक्षित विश्वपदार्थ सतत्वः भावपरामृत निर्भर पूर्णे पर्यहमात्मनि निर्वृतिमेमि। मानसगोचरमेति यदैव क्लेशदशातनुतापविधात्री क्लेशदशातनुतापविधात्री क्लेशदशातनुतामविधाय नाथ तदैव मम त्वद्भेदस्तोत्रपरामृतवृष्टिरुदेति। शङ्कर सत्यमिदं व्रतदानस्नानतपो भवतापविदारि तावकशस्त्रपरामृतचिन्ता स्यन्दति चेत्तसि निर्वृतिधारा। नृत्यति गायति ऋष्यति गाढं संविधियं मम भैरवनाथ त्वां प्रियमाप्य सुदर्शनमेकं दुर्लभमन्यजनैः समयज्ञं। वसुरसपौषे कृष्णदशम्यामभिनवगुप्तस्तवमिममकरु येन विभुर्भवमरुसन्तापं शमयति जनस्य झटिति दयालु। तन्मयमेतदशेषमिदानीं भाति मम त्वदनुग्रहशक्त्या वञ्च महेश सदैव ममात्मा स्वात्ममयं मम तेन समस्तम्। स्वात्मनि विश्वगते त्वयि नाथे तेन न संसृतिभीतिकथास्ति सत्स्वपि दुर्धर दुःखविमोहत्रासविधायिषु कर्मगणेषु। अन्तकमां प्रतिमादृशमेनां क्रोधकरालतमां विनिधेहि शङ्कर सेवन चिन्तन धीरो भीषण भैरव शक्तिमयोऽस्मि। अत्थमुपोढभवन्मय संविद्दीधितिदारितभूरितमिश्र मृत्युयमान्तक कर्म पिशाचैर्नाथ नमोऽस्तु न जातु बिभेमि। प्रोदित सत्य विबोध मरीचि प्रेक्षित विश्वपदार्थ सतत्वः भावपरामृत निर्भर पूर्णे पर्यहमात्मनि निर्वृतिमेमि। मानसगोचरमेति यदैव क्लेशदशातनुतापविधात्री क्लेशदशातनुतापविधात्री क्लेशदशातनुतामविधाय नाथ तदैव मम त्वद्भेदस्तोत्रपरामृतवृष्टिरुदेति। शङ्कर सत्यमिदं व्रतदानस्नानतपो भवतापविदारि तावकशस्त्रपरामृतचिन्ता स्यन्दति चेत्तसि निर्वृतिधारा। नृत्यति गायति ऋष्यति गाढं संविधियं मम भैरवनाथ त्वां प्रियमाप्य सुदर्शनमेकं दुर्लभमन्यजनैः समयज्ञं। वसुरसपौषे कृष्णदशम्यामभिनवगुप्तस्तवमिममकरु येन विभुर्भवमरुसन्तापं शमयति जनस्य झटिति दयालु। तन्मयमेतदशेषमिदानीं भाति मम त्वदनुग्रहशक्त्या वञ्च महेश सदैव ममात्मा स्वात्ममयं मम तेन समस्तम्। स्वात्मनि विश्वगते त्वयि नाथे तेन न संसृतिभीतिकथास्ति सत्स्वपि दुर्धर दुःखविमोह। विधायिषु कर्मगणेषु। अन्तकमां प्रतिमादृशमेनां क्रोधकरालतमा विनिधेहि। शङ्कर सेवन चिन्तन धीरो भीषण भैरव शक्तिमयोऽस्मि। अत्थमुपोढभवन्मय संविद्दीधिति दारित भूरितमिस्र मृत्युयमान्तक कर्म पिशाचैर्नाथ नमोऽस्तु न जातु बिभेमि। प्रोदित सत्य विबोध मरीचि प्रेक्षित विश्वपदार्थ सतत्वः भावपरामृत निर्भर पूर्णे पर्यहमात्मनि निर्वृतिमेमि। मानसगोचरमेति यदैव क्लेशदशातनुतापविधात्री क्लेशदशातनुतापविधात्री क्लेशदशातनुतामविधाय नाथ तदैव मम त्वद्भेदस्तोत्रपरामृतवृष्टिरुदेति। शङ्कर सत्यमिदं व्रतदानस्नानतपो भवतापविदारि तावकशस्त्रपरामृतचिन्ता स्यन्दति चेत्तसि निर्वृतिधारा। नृत्यति गायति ऋष्यति गाढं संविधियं मम भैरवनाथ त्वां प्रियमाप्य सुदर्शनमेकं दुर्लभमन्यजनैः समयज्ञं। वसुरसपौषे कृष्णदशम्यामभिनवगुप्तस्तवमिममकरो येन विभुर्भवमरुसन्तापं शमयति जनस्य झटिति दयालु। तन्मयमेतदशेषमिदानीं भाति मम त्वदनुग्रहशक्त्या वञ्च महेश सदैव ममात्मा स्वात्ममयं मम तेन समस्तम्। स्वात्मनि विश्वगते त्वयि नाथे तेन न संसृतिभीतिकथास्ति सत्स्वपि दुर्धर दुःखविमोहत्रासविधायिषु कर्मगणेषु। अन्तकमां प्रतिमादृशमेनां क्रोधकरालतमा विनिधेहि। शङ्कर सेवन चिन्तन धीरो भीषण भैरव शक्तिमयोऽस्मि। अत्थमुपोढभवन्मय संविद्दीधिति दारित भूरितमिस्र मृत्युयमान्तक कर्म पिशाचैर्नाथ नमोऽस्तु न जातु बिभेमि। प्रोदित सत्य विबोध मरीचि प्रेक्षित विश्वपदार्थ सतत्वः भावपरामृत निर्भर पूर्णे पर्यहमात्मनि निर्वृतिमेमि। मानसगोचरमेति यदैव क्लेशदशातनुतापविधात्री क्लेशदशातनुतापविधात्री क्लेशदशातनुतामविधाय नाथ तदैव मम त्वद्भेदस्तोत्रपरामृतवृष्टिरुदेति। शङ्कर सत्यमिदं व्रतदानस्नानतपो भवतापविदारि तावकशस्त्रपरामृतचिन्ता स्यन्दति चेत्तसि निर्वृतिधारा। नृत्यति गायति ऋष्यति गाढं संविधियं मम भैरवनाथ त्वां प्रियमाप्य सुदर्शनमेकं दुर्लभमन्यजनैः समयज्ञं। वसुरसपौषे कृष्णदशम्यामभिनवगुप्तस्तवमिममकरो येन विभुर्भवमरुसन्तापं शमयति जनस्य झटिति दयालु। तन्मयमेतदशेषमिदानीं भाति मम त्वदनुग्रहशक्त्या। त्वं च महेश सदैव ममात्मा स्वात्ममयं मम तेन समस्तम्। स्वात्मनि विश्वगते त्वयि नाथे तेन न संसृतिभीतिकथास्ति। सत्स्वपि दुर्धर दुःखविमोहत्रासविधायिषु कर्मगणेषु। अन्तकमां प्रतिमादृशमेनां क्रोधकरालतमां विनिधेहि। शङ्कर सेवन चिन्तन धीरो भीषण भैरव शक्तिमयोऽस्मि। अत्थमुपोढभवन्मय संविद्दीधिति दारित भूरितमिस्र मृत्युयमान्तक कर्म पिशाचैर्नाथ नमोऽस्तु न जातु बिभेमि। प्रोदित सत्य विबोध मरीचि प्रेक्षित विश्वपदार्थ सतत्वः भावपरामृत निर्भर पूर्णे पर्यहमात्मनि निर्वृतिमेमि। मानसगोचरमेति यदैव क्लेशदशातनुतापविधात्री क्लेशदशातनुतापविधात्री क्लेशदशातनुतामविधाय नाथ तदैव मम त्वद्भेदस्तोत्रपरामृतवृष्टिरुदेति। शङ्कर सत्यमिदं व्रतदानस्नानतपो भवतापविदारि तावकशस्त्रपरामृतचिन्ता स्यन्दति चेत्तसि निर्वृतिधारा। नृत्यति गायति ऋष्यति गाढं संविधियं मम भैरवनाथ त्वां प्रियमाप्य सुदर्शनमेकं दुर्लभमन्यजनैः समयज्ञं। वसुरसपौषे कृष्णदशम्यामभिनवगुप्तस्तवमिममकरो येन विभुर्भवमरुसन्तापं शमयति जनस्य झटिति दयालु। तन्मयमेतदशेषमिदानीं भाति मम त्वदनुग्रहशक्त्या त्वं च महेश सदैव ममात्मा स्वात्ममयं मम तेन समस्तम्। स्वात्मनि विश्वगते त्वयि नाथे तेन न संसृतिभीतिकथास्ति। सत्स्वपि दुर्धर दुःखविमोहत्रासविधायिषु कर्मगणेषु। अन्तकमां प्रतिमादृशमेनां क्रोधकरालतमां विनिधेहि। शङ्कर सेवन चिन्तन धीरो भीषण भैरव शक्तिमयोऽस्मि। अत्थमुपोढभवन्मय संविद्दीधिति दारित भूरितमिस्र मृत्युयमान्तक कर्म पिशाचैर्नाथ नमोऽस्तु न जातु बिभेमि। प्रोदित सत्य विबोध मरीचि प्रेक्षित विश्वपदार्थ सतत्वः भावपरामृत निर्भर पूर्णे पर्यहमात्मनि निर्वृतिमेमि। मानसगोचरमेति यदैव क्लेशदशातनुतापविधात्री क्लेशदशातनुतापविधात्री क्लेशदशातनुतामविधाय नाथ तदैव मम त्वद्भेदस्तोत्रपरामृतवृष्टिरुदेति। शङ्कर सत्यमिदं व्रतदानस्नानतपो भवतापविदारि तावकशस्त्रपरामृतचिन्ता स्यन्दति चेत्तसि निर्वृतिधारा। नृत्यति गायति ऋष्यति गाढं संविधियं मम भैरवनाथ त्वां प्रियमाप्य सुदर्शनमेकं दुर्लभमन्यजनैः। समयज्ञं। वसुरसपौषे कृष्णदशम्यामभिनवगुप्तस्तवमिममकरोत्। येन विभुर्भवमरुसन्तापं शमयति जनस्य झटिति दयालु। तन्मयमेतदशेषमिदानीं भाति मम त्वदनुग्रहशक्त्या। त्वं च महेश सदैव ममात्मा स्वात्ममयं मम तेन समस्तम्। स्वात्मनि विश्वगते त्वयि नाथे तेन न संसृतिभीतिकथास्ति। सत्स्वपि दुर्धर दुःखविमोहत्रासविधायिषु कर्मगणेषु। अन्तकमां प्रतिमादृशमेनां क्रोधकरालतमां विनिधेहि। शङ्कर सेवन चिन्तन धीरो भीषण भैरव शक्तिमयोऽस्मि। अत्थमुपोढभवन्मय संविद्दीधिति दारितभूरितमिस्र। मृत्युयमान्तक कर्म पिशाचैर्नाथ नमोऽस्तु न जातु बिभेमि। प्रोदित सत्य विबोध मरीचि प्रेक्षित विश्वपदार्थ सतत्वः। भावपरामृत निर्भर पूर्णे पर्यहमात्मनि निर्वृतिमेमि। मानसगोचरमेति यदैव लेशदशातनुतापविधात्री। लेशदशातनुतापविधात्री। लेशदशातनुतामविधाय नाथ तदैव मम त्वद्भेदस्तोत्रपरामृतवृष्टिरुदेति। शङ्कर सत्यमिदं व्रतदानस्नानतपो भवतापविदारि। तावकशस्त्रपरामृतचिन्ता स्यन्दति चेत्तसि निर्वृतिधारा। नृत्यति गायति ऋष्यति गाढं संविधियं मम भैरवनाथ। त्वां प्रियमाप्य सुदर्शनमेकं दुर्लभमन्यजनैः समयज्ञं। वसुरसपौषे कृष्णदशम्यामभिनवगुप्तस्तवमिममकरोत्। येन विभुर्भवमरुसन्तापं शमयति जनस्य झटिति दयालु। तन्मयमेतदशेषमिदानीं भाति मम त्वदनुग्रहशक्त्या। त्वं च महेश सदैव ममात्मा स्वात्ममयं मम तेन समस्तम्। स्वात्मनि विश्वगते त्वयि नाथे तेन न संसृतिभीतिकथास्ति। सत्स्वपि दुर्धर दुःखविमोहत्रासविधायिषु कर्मगणेषु। अन्तकमां प्रतिमादृशमेनां क्रोधकरालतमां विनिधेहि। शङ्कर सेवन चिन्तन धीरो भीषण भैरव शक्तिमयोऽस्मि। अत्थमुपोढभवन्मय संविद्दीधिति दारितभूरितमिस्र। मृत्युयमान्तक कर्म पिशाचैर्नाथ नमोऽस्तु न जातु बिभेमि। प्रोदित सत्य विबोध मरीचि प्रेक्षित विश्वपदार्थ सतत्वः। भावपरामृत निर्भर पूर्णे पर्यहमात्मनि निर्वृतिमेमि। मानसगोचरमेति यदैव लेशदशातनुतापविधात्री। लेशदशातनुतापविधात्री। लेशदशातनुतामविधाय नाथ तदैव मम त्वद्भेदस्तोत्रपरामृतवृष्टिरुदेति। शङ्कर सत्यमिदं व्रतदानस्नानतपो भव। शस्त्रपरामृतचिन्ता स्यन्दति चेत्तसि निर्वृतिधारा। नृत्यति गायति हृष्यति गाढं संविधियं मम भैरवनाथ। त्वां प्रियमाप्य सुदर्शनमेकं दुर्लभमन्यजनैः समयज्ञम्। वसुरसपौषे कृष्णदशम्यामभिनवगुप्तस्तवमिममकरो। येन विभुर्भवमरुसन्तापं शमयति जनस्य झटिति दयालु। तन्मयमेतदशेषमिदानीं भाति मम त्वदनुग्रहशक्त्या। त्वं च महेश सदैव ममात्मा स्वात्ममयं मम तेन समस्तम्। स्वात्मनि विश्वगते त्वयि नाथे तेन न संसृतिभीतिकथास्ति। सत्स्वपि दुर्धर दुःखविमोहत्रासविधायिषु कर्मगणेषु। अन्तकमां प्रतिमादृशमेनां क्रोधकरालतमां विनिधेहि। शङ्करसेवनचिन्तनधीरो भीषणभैरवशक्तिमयोऽस्मि। अत्थमुपोढभवन्मयसंविद्दीधिति दारितभूरितमिस्र। मृत्युयमान्तककर्मपिशाचैर्नाथ नमोऽस्तु न जातु बिभेमि। प्रोदितसत्यविबोधमरीचि प्रेक्षितविश्वपदार्थसतत्वः। भावपरामृतनिर्भरपूर्णे पर्यहमात्मनि निर्वृतिमेमि। मानसगोचरमेति यदैव क्लेशदशातनुतापविधात्री। क्लेशदशातनुतापविधात्री। क्लेशदशातनुतामविधाय नाथ तदैव मम त्वद्भेदस्तोत्रपरामृतवृष्टिरुदेति। शङ्कर सत्यमिदं व्रतदानस्नानतपो भवतापविदारि। तावकशस्त्रपरामृतचिन्ता स्यन्दति चेत्तसि निर्वृतिधारा। नृत्यति गायति हृष्यति गाढं संविधियं मम भैरवनाथ। त्वां प्रियमाप्य सुदर्शनमेकं दुर्लभमन्यजनैः समयज्ञम्। वसुरसपौषे कृष्णदशम्यामभिनवगुप्तस्तवमिममकरो। येन विभुर्भवमरुसन्तापं शमयति जनस्य झटिति दयालु। तन्मयमेतदशेषमिदानीं भाति मम त्वदनुग्रहशक्त्या। त्वं च महेश सदैव ममात्मा स्वात्ममयं मम तेन समस्तम्। स्वात्मनि विश्वगते त्वयि नाथे तेन न संसृतिभीतिकथास्ति। सत्स्वपि दुर्धर दुःखविमोहत्रासविधायिषु कर्मगणेषु। अन्तकमां प्रतिमादृशमेनां क्रोधकरालतमां विनिधेहि। शङ्करसेवनचिन्तनधीरो भीषणभैरवशक्तिमयोऽस्मि। अत्थमुपोढभवन्मयसंविद्दीधिति दारितभूरितमिस्र। मृत्युयमान्तककर्मपिशाचैर्नाथ नमोऽस्तु न जातु बिभेमि। प्रोदितसत्यविबोधमरीचि प्रेक्षितविश्वपदार्थसतत्वः। भावपरामृतनिर्भरपूर्णे पर्यहमात्मनि निर्वृतिमेमि। मानसगोचरमेति यदैव क्लेशदशातनुतापविधात्री। लेशदशातनुतापविधात्री। लेशदशातनुतामविधाय नाथ तदैव मम त्वद्भेदस्तोत्रपरामृतवृष्टिरुदेति। शङ्कर सत्यमिदं व्रतदानस्नानतपो भवतापविदारि। तावकशस्त्रपरामृतचिन्ता स्यन्दति चेत्तसि निर्वृतिधारा। नृत्यति गायति ऋष्यति गाढं संविधियं मम भैरवनाथ। त्वां प्रियमाप्य सुदर्शनमेकं दुर्लभमन्यजनैः समयज्ञम्। वसुरसपौषे कृष्णदशम्यामभिनवगुप्तस्तवमिममकरो। येन विभुर्भवमरुसन्तापं शमयति जनस्य झटिति दयालु।